मण्डलमण्डनधरणिधरमण्डलाखण्डलस्य निखिलसुरासुरवन्दितवराहक्षेत्रविभूषणस्य शेषाचलगरुडाचलवृषभाचलनारायणाचलाञ्जनाचलादिशिखरिमालाकुलस्य नादमुखबोधनिधिवीधिगुणसाभरणसत्त्वनिधितत्त्वनिधिभक्तिगुणपूर्ण श्रीशैलपूर्णगुणवशं वद परमपुरुषकृपापूर विभ्रमदतुङ्गशृङ्गगलद्गगनगङ्गासमालिङ्गितस्य सीमातिगगुणरामानुजमुनिनामाङ्कितबहुभूमाश्रयसुरधामालयवनरामायतवनसीमापरिवृत विशङ्कटतटनिरन्तरविजृम्भितभक्तिरस निर्झरानन्तार्याहार्यप्रस्रवणधारापूरविभ्रमद सलिलभरभरितमहातटाकमण्डितस्य कलिकर्दममलमर्दनकलितोद्यमविलसद्यमनियमादिममुनिगणनिषेव्यमाण प्रत्यक्षीभवन्निजसलिलमज्जननमज्जननिखिलपापनाशनपापनाशनतीर्थाध्यासितस्य मुरारिसेवकजराधिपीडितनिरार्तिजीवननिराशभूसुरपरातिसुन्दर सुर।